अस्तु मान्यः। मङ्गलाचरणं कुर्मः अद्यतनपाठाय। ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः परमात्मने। आम्, अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य तत्र अस्माकं क्रमे नवविंशः पाठः गतपाठः प्रवृत्तः। तत्र शम्भोः अष्टचत्वारिंशतिनामसु कानिचन नामानि अस्माभिः गते पाठे पठितानि। तत्र पद्यम् इत्थं लक्षितम्। शम्भुरीशः पशुपतिः शिवः शूली महेश्वरः ईश्वरः शर्व ईशानः शङ्करश्चन्द्रशेखरः इति। अद्य तावत् अस्य स्वर्गवर्गस्य अस्माकं क्रमे त्रिंशस्य पाठस्य आरम्भः भवति। तत्र शम्भु नाम्नां प्रतिपादकेषु पद्येषु अधुना अग्रिमं पद्यं वयं पश्यामः। तत्र अग्रिमं पद्यम् एवं भवति। क्षणमेकम्। केऽपि प्रविशन्ति। अस्तु। आ, आ, अत्र पश्यन्तु, एकत्रिंशं पद्यं भवन्तः पश्यन्तः स्युः एव। भूतेशः भूतेशः खण्डपरशुः गिरीशो गिरिशो मृडः मृत्युञ्जयः कृत्तिवासाः पिनाकी प्रमथाधिपः इति किञ्चन कश्चन श्लोकः। एतं श्लोकं पुरस्कृत्य अधुना एकैकस्य शब्दस्य विचारं कुर्मः अद्य। भूतेशः इति अस्ति। तत्र पश्यन्तु, भूतानाम् ईशः। अत्र पश्यन्तु, भूतानाम् ईशः षष्ठी तत्पुरुषसमासः अस्ति। तत्र भूतशब्दः भूधातोः कृतप्रत्ययं विधाय सिद्धः भवति। अ, भूताः नाम दृश्यमानाः जडजङ्गमपदार्थाः, सजीवाः निर्जीवाः वा, तेषां सः ईशः भवति। ईश शब्द विषये पूर्वमपि चर्चा प्रवृत्ता। ईश ऐश्वर्ये इति धातोः कप्रत्ययं विधाय इगुपधः इगुपधज्ञा प्रीकिरः कः इति ईश शब्दः सिद्धः भवति इति। आ, एकक्षण। अस्तु। ततः शब्दान्तरम् अस्ति खण्डपरशुः। अग्रिमं पदं किं तत्र? खण्डपरशुः। एतत् सम्यक्। तद्विषये किं कथयति? पश्यन्तु, आदौ खण्डशब्दस्य विषये कथयति। खण्डयतीति खण्डः इति नाम खण्डनं करोति, खण्डयति। हम्म? खडि धातुः एव अत्र भवति। तस्मात् तत्र घञ् प्रत्यये सति
खण्डः इति शब्दः सिद्धः भवति। साक्षात् हा न खडि खडि इत्येव धातुः सत्यम् इदित्वात् नुम् भवति। एकवारं तस्य धातोः वयं दर्शनं कुर्मः। खण्ड खण्ड हा खडि मथन मन्थार्थे भेदनार्थे च हा चुरादिस्थः अतएव तेन भेदनार्थः धातुः स्वीकृतः व्याख्यात्र। चुरादौ यः णिच् सः तु स्वार्थे भवति इति वयं जानीमः। सम्यक्। अतः खण्डयति इति नाम यः खण्डनं करोति तथा चेत् तर्हि तु अच् प्रत्ययः अत्र भवेत्। नन्दीग्रहि पचादिभ्यो ल्युणिन्यचः कर्तृर्थे अच् प्रत्ययः। णिचः तु तत्र णेर्णिति इत्यनेन लोपः अवगन्तव्यः। क्षणमेकं पश्यामः। हा अग्रे खण्डशब्दः यदा ज्ञातः नाम भेदनं भिदिर्विदारणे नाम विदारणं करोति शिर शि शिरश्छेदनादिना तत्र खण्डं करोति इति। तर्हि तादृशः खण्डः परशुः अस्य अथवा यस्य उभयतः अपि वक्तुं शक्यते बहुव्रीहिः भवति एवं खलु। परशु इति शब्दः शस्त्रविशेषार्थे प्रयुज्यते। परान् शत्रून् शृणाति अर्थात हिनस्ति नाम शत्रूणां हिंसां करोति यः सः परशुः भवति। शृहिंसायाम् आङ् परयोः खनिश्रुभ्यां डिच् इति उणादिसूत्रेण अत्र कुप् प्रत्ययः भवति स च डित् प्रत्ययः भवति। अस्त्रविशेषार्थे एषः शब्दः साध्यते। अतः तत्र खण्डः परशुः नाम तादृशः परशुः अस्य वर्तते यः खण्डः अस्ति नाम खण्डयति भेदनं करोति दुष्टानां राक्षसानां वा शिरश्छेदनं करोति। अतः एषः शिवः खण्डपरशुः भवति इति अभिप्रायः। महोदय खण्ड इति भुवादिगणे आम् तत्र मत् इति अर्थः अस्ति विलोडने इति वा? पश्यामः। मन्थे आम् खडि मन्थे अत्र अस्ति खलु मथना आम आम। मथना टुकड़ा टुकड़ा। मथना मतलब कि वही जो हम दही में मधानी हाँ डाल करके परंतु विलो विलोडने महोदय मंथिति विलोडने। विलोडने मंथ विलोडने धातुः अपि अस्ति। पुनः अन्येपि अर्थाः यथा एतेन अन्ये ये अर्थाः लिखिताः खलु टू ब्रेक। हाँ टुकड़ा टुकड़ा करना टुकड़ा हिंसा टुकड़ा। इत्यादि तत् धातूनाम् अनेकार्थत्वं पुरस्कृत्य सिद्ध्यति। अस्तु मथ। प्रसिद्धार्थः मन्थार्थः परन्तु अन्येपि प्रयोगाः एवं दृश्यन्ते अतः तथा सः उक्तवान्। साक्षात् भेदनार्थे तु चुरादुः अस्ति एव। खण्डते इति भवति वा भ्वादि एकवारं द्रष्टव्यम्। आत्मनेपदी आमाम् खण्ड खण्डते खण्डेते खण्डन्ते इति अस्तु। तथा। अग्रिमं शब्दं भवन्तः पश्यन्ति गिरीशः इति। एकक्षणम्। गिरीशः तत्रापि षष्ठी तत्पुरुषः स्वीकृतः गिरेः ईशः गिरीशः इति। सम्यक्। तत्र गिरि ईशः सवर्णदीर्घः भवति गिरीशः इति। तत्र गृधातोः इ प्रत्ययं कृत्वा उणादिसूत्रमेकं वर्तते गिरति धारयति इत्यादि तेन इ प्रत्ययं कृत्वा गिरिशब्दः साध्यते गृ इ। तत्रैव नाम इ प्रत्ययः अपि च धातोः गुणः गर् इ अकारस्य इकारादेशः गिर् इ गिरि एवं शब्दः साध्यते। स्वातन्त्र्येण यदा अग्रे पठिष्यते एषः शब्दः तदा इतोपि विचारं करिष्यामः अत्र।
ईशशब्दः तु साधितः एव। गिरीशः इति। सम्यक्। सः कैलासपर्वते भवति, अतः पर्वतानाम् ईशः स्वामी भवति इत्यपि वदन्ति, अतः शिवः गिरीशः अपि अस्ति। रेफात् परतः दीर्घः ईकारः अस्मिन् शब्दे अस्ति। तादृशः अपि एकः शब्दः दृश्यते यस्मिन् रेफात् परे ह्रस्वः इकारः अस्ति, अतः गिरिशः इत्यपि भवति, परन्तु व्युत्पत्तिभेदः भवति। कथं तत् पश्यामः। पश्यन्तु। गिरिः आश्रयत्वेन अस्य अस्ति, हम्म? इति अर्थे तत्र लोमादिपामादिपिच्छादिभ्यः शने लचः इति एकं सूत्रं भवति। तेन सूत्रेण मतुबर्थे, हम्म, तत् अस्य अस्ति, तत् अस्मिन् अस्ति इति वा अर्थे श इति प्रत्ययः विधीयते। लोमादिपामादिपिच्छादिभ्यः शने लचः। एषः शप्रत्ययः तद्धितप्रत्ययः भवति। पञ्चमाध्याये अस्ति खलु, अतः तद्धितप्रत्ययः भवति। अत एव अत्र श इति व्यञ्जनस्य इत् संज्ञा न भवति। कुतः? तत्र लशक्व तद्धिते इत्यत्र अतद्धिते इति निषेधात्। अतः शकारः एवमेव तिष्ठति। अतः गिरि श गिरिश कोऽर्थः? तदेव, नाम यः आश्रयत्वेन गिरिम् आश्रयत्वेन गिरिः यस्य वर्तते, नाम गिरौ सः तिष्ठति, अतः सः गिरिशः अपि अस्ति इति अस्ति। अत्र अन्यः अपि कश्चन प्रकारः अस्ति, एतेन सः समर्थितः एव अस्ति। स्वामी तु कश्चन स्वामी अस्ति, कोशकारः। गिरिंष्यति उपभोगेन तनु करोति, शोतनुकरणे इति धातोः डप् प्रत्ययम् उक्तवान्। वार्तिकमपि अस्ति, गिरौ डश्छन्दसि वेदे भवति। गिरौ शेते इति वा, नाम गिरि उपपदे शोधातोः डप् प्रत्ययं कृत्वापि गिरिशशब्दः सिद्धः भवति। तथा चेत् गिरि शो ड ड एतस्य अ अवशिष्यते, टेः लोपः, गिरि श अ गिरिश। एवं गिरौ शेते इत्यपि भवति। तत्र शीं शयने धातुः स्वीकरणीयः। गिरि शी ड पूर्वदेव शी इत्यत्र टी लोपः भवति, गिरिश एवमपि सम्भवति। गिरौ डश्छन्द इत्यनेन डप् प्रत्ययः भवति। लोके तु आशु शुक्षणिवत् आशुशुक्षणिवत् इत्याह, नाम वैदिकाः भवन्ति, परन्तु ते प्रयोगः गिरौ डश्छन्दसि इत्यनेन गिरि इति उपपदे शी धातोः अथवा शो धातोः डप् प्रत्ययः वेदे भवति। हम्म। वेदे तु गिरिशशब्दः शिवार्थे प्रयुक्तः एव भवति, अतः एवमपि एषः शब्दः सिद्धः भवति इति भावः। सम्यक्। अग्रिमं नाम पश्यामः चेत् मृडः इति अस्ति। तत्र किं कथयति? मृडति धातुः अस्ति मृड सुखने, इगुपदः एषः धातुः, अतः इगुपधज्ञा प्रीकिरः कः इत्यनेन सूत्रेण कप् प्रत्ययः भवति, तस्य अ अवशिष्यते। कित्, अतः लघुपदगुणः अपि ऋकारस्य न भवति, सः ऋकारः तथैव तिष्ठति ङिति च इति निषेधात्। मृड्णाति वा, मृड चात् क्षोधे इति, तथा चेत् अत्र नाम क्रयादिस्थः अपि धातुः अस्ति, तं धातुं स्वीकृत्य अपि कप् प्रत्ययेन मृडः शब्दः साधयितुं शक्यते। नाम यः सुखं करोति सः मृडः भवति इति। मृडाणि रुद्राणि शिव शिव भवानी इति जपतः इति देव्यपराधस्तोत्रे अपि तत्र प्रयोगः दृश्यते। मृडाणि नाम मृडस्य पत्न्याः कृते। इन्द्रवरुण मृड, अत्र मृड शब्दः तत्र सूत्रकारेणापि पठितः खलु। किमस्ति सूत्र?
इंद्रवरुण भव शर्व रुद्र मृड हिमारण्य यव यवन मातुलाचार्याणामानुकु इंद्राणि वरुणानि भवानि शर्वाणि रुद्राणि मृडानि हिमानि इत्यादयः प्रयोगाः अत्र सिद्ध्यन्ति स्त्रीप्रत्ययस्य विशेषः अस्तु एवमेव स्मृतम्। हा, अग्रिमः शब्दः कः? अग्रिमः शब्दः भवति म्, आम्, मृत्युञ्जयः इति। पश्यामः तद्विषये किं कथयति। मृत्युञ्जयति इति कथयति। तत्र मृत्यु इति उपपदं भवति। म्रियते अस्मात् इति मृत्युः, मृङ् प्राणत्यागे इति धातोः भुजि मृङ्भ्यां युक् त्युकौ अनेन सूत्रेण त्युक् इति प्रत्ययः क्रियते, तस्य त्यु इति अवशिष्यते, स च कित्, अतः मृत्यु मृत्यु इति तत्र रूपं सिद्धं भवति। एवञ्च तत्र मृत्युं जयति नाम मृत्योः उपरि यस्य जयः भवति, हम्म, यः न मृत्युः यं न बध्नाति मृत्युः यस्य वशे भवति, स मृत्युं जितवान् भवति। अतः कथयति मृत्युञ्जयति इति विग्रहे मृत्युमिति कर्मणि उपपदे सति संज्ञायां भर्तृविजि समग्रं सूत्रं भवति। संज्ञायां भर्तृऋजिधारि सहितपिदमः अनेन सूत्रेण तस्मिन् सूत्रे जि जि इति धातुः अपि पठितः अस्ति, पश्यन्तु। तर्हि मृत्युम् इति उपपदे जि धातोः खच् प्रत्ययः भवति, खचः अ अवशिष्यते। तर्हि मृत्युं मृत्यु अम् जि खच् जि अ धातोः गुणः सार्वधातुकारधातुकयोः अयादेशः मृत्यु अम् जे अ जय अ मृत् सुबधातु प्रातिपदिकेन अम् इत्यस्य लुक् मृत्यु जय। ततः खिदन्तः प्रत्ययः यदा परतः भवति तदा मुम् आगमः भवति। अरुर्दुषदजन्तस्य मुम् इत्यनेन मुमागमे मृत्यु मु जयः मकारस्य अनुस्वारः परसवर्णत्वेन ञकारः एव लभ्यते। मृत्युञ्जयः मृत्युञ्जयशब्दात् पुनः मृत्युञ्जयः इति रूपं सिद्धं भवति। सम्यक्। कृत्तिवासाः, सः शिवः कृत्तिवासाः भवति। कोऽर्थः इति चेत् पश्यन्तु, कृत्तिः अर्थात् चर्म, वासः अर्थात् वस्त्रम्। हम्म? अ, तत्र वासस् शब्दः भवति। एकः वासः शब्दः निवासार्थे भवति, सः न। एकः शब्दः भवति नपुंसकलिङ्गे, श्रुतं स्यात् भवति वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि गीतायां। वासः वाससि वासांसि वस्त्रार्थे तत् भवति। हा, कृत्तिः नाम चर्म भवति। कृष्णसारादिचर्म नाम कृष्णमृगस्य चर्मविशेषः भवति, तत् वस्त्रं सः धरति, तादृशः शिवः भवति। तत्र केचन न कृष्णमृगस्य चर्म आसनत्वेनापि स्वीकुर्वन्ति, केचन व्याघ्रचर्म आसनत्वेन स्थापयन्ति अवधूताः। तत्र मृगः हन्यते ततः परं तस्य चर्म स्वीक्रियते इति न, अथवा व्याघ्रः हन्यते ततः परं तस्य चर्म स्वीक्रियते इति न। स्वाभाव्येन मृतश्चेदपि तस्य चर्म प्रयोगे आगन्तुं शक्नोति खलु। अतः आपका शिव जी तो हिंसक है जी, हैं? आप तो आप आपके धर्म में स्वयं हिंसा है और
अहिंसा का पाठ हमें पढ़ाते हैं इति विधर्मिणः कथयन्ति, परन्तु तथा न, समन्वयनं बहुभिः प्रकारैः भवितुमर्हति। हाँ, कृत्तिशब्दः कृतिच्छेदने इति धातोः तस्य कृत् अवशिष्यते, क्तिन् प्रत्यये सति कृत्तिः, कृत्ति इति शब्दः सिद्धः भवति। अग्रे मूले आगमिष्यति शब्दः कोशे एव। वासः इति तु वासस् इति शब्दः तत्र मया उक्तः खलु, तत्र वस आच्छादने इति धातोः असुन् प्रत्ययः भवति, वसेर्णित्, हा? उपधा वृद्ध्यादिकं कृत्वा वासस् इति असुनेतस्य अस् अवशिष्यते, वासस्, वासः, वाससि, वासांसि। एष अपि शब्दः पृथक्तया अग्रे आगमिष्यति वस्त्रार्थे, तत्र इतोपि चर्चा भविष्यति। अतः शिवः किमुक्तं तत्र, कृतिवासाः, पश्यन्तु, कृति वासस् इति शब्दः यद्यपि नपुंसकलिङ्गे अस्ति, मनस् इतिवत्, मनः मनसि मनांसि, परन्तु बहुव्रीहिसमासकारणात् अत्र परलिङ्ग नाम अन्यपदार्थलिङ्गप्रवेशः जायते। अन्यपदार्थः कः अस्ति? शिवः, स च पुल्लिङ्गे, अतः बहुव्रीहि समासरूपेण निष्पन्नं पदमधुना पुल्लिङ्गे ज्ञेयम्। अतः कृत्तिवासाः, कृत्तिवाससौ, कृत्तिवाससः, एवं रूपाणि अत्र भवन्ति, न तु कृत्तिवासः, कृत्तिवासांसि, कृत्तिवाससि, कृत्तिवासांसि एवं न भवन्ति। अग्रिमं पदं पश्यामः, पिनाकी इति अस्ति। तत्र कथयति, पिनाकः अस्य अस्ति इति पिनाकी। पिनाकशब्दः पालरक्षणे इति धातोः अथवा पनस्तुतौ इति धातोः पिनाकादयश्च इति उणादिसूत्रेण आकप्रत्ययान्तः शब्दः निपात्यते। धातोः इकारादिकं सर्वं तत्र निपातनादेव भवति। तत्र शिवस्य धनुषः अर्थे पिनाकशब्दः प्रसिद्धः। अतः पिनाकः अस्य अस्ति इत्यर्थे पिनाक इति शब्दात् इनि प्रत्यये पिनाक इन् यस्येति चैतन्येन ककारोत्तरवर्तिनः अकारस्य लोपः, पिनाकिन्, यथा स्वामिन् शब्दस्य रूपाणि भवन्ति तद्वदेव पिनाकी, पिनाकिनौ, पिनाकिनः, एवं रूपाणि अत्र अवगन्तव्यानि। मन्यः श्लोके अन्तिमं नाम अस्ति, अन्तिमं पदं वर्तते प्रमथाधिपः इति। तत्र षष्ठी तत्पुरुषपरतया विग्रहः क्रियमाणः अस्ति, प्रमथानाम् अधिपः, एवं खलु। प्रमथाः नाम शिवस्य परिषदि विद्यमानाः पारिषदाः। यथा तत्र नन्दी अपि अस्ति, हा? तत्र गणपतिः अपि अस्ति, पार्वती अपि अस्ति, हा? शृङ्गी, भृङ्गी इत्यादयः बहवः सन्ति। बहु रुचिकरः अपि च तत्र किमुच्यते, काव्यास्वादनदृष्ट्या शिवस्य वृत्तान्तम् अत्यन्तं मनोहारी भवति। यदि वयं शिवपुराणं पठामः अथवा शिवस्य विषये तस्य परिवारः कीदृशः भवति, तथा। अतः ते तस्य पारिषदाः ये वर्तन्ते, नाम शिवस्य काचित् परिषद् अस्ति, तत्र मन्त्रणा सर्वं भवति, किं किं करणीयं, किं न करणीयं, हा? अतः तस्य पारिषदाः ये भवन्ति ते प्रमथाः। तेषाम् एषः शिवः अधिपः भवति। अधिपो नाम स्वामी, अधिपाति इत्यर्थे अधिपूर्वकात् पारक्षणे इति धातोः कप् प्रत्यये अधिपति शब्दः सिद्धः भवति। अधिपाति न अधिपाति रक्षति, अधिपः, अधिप शब्दः अस्ति खलु, अधिपाक,
किमस्ति तद् आतश्चोपसर्गे इति सूत्रेण कप् प्रत्ययः अपि च तत्र किमुच्यते धातोः आकारस्य आतोलोपि चैतन्येन लोपः भवति अधिप् अधिप पृथक्तया अग्रे एष अपि शब्दः आगमिष्यति अधुना तु समासकारणात् मध्ये पतितः वर्तते विस्तरेण चर्चा अग्रे भविष्यति अतः प्रमथानां सह ईशः अधिपः भवति अतः प्रमथाधिपः अस्माकं शिवः भवति इति एवञ्च एकं पद्यमिदम् अस्माभिः पठितम् इतोपि नामानि अवशिष्टानि सन्ति तेषां नाम्नां विषये वयम् अग्रिमपाठे क्रमशः एकैकं श्लोकं पद्यं पुरस्कृत्य पठन्तः गमिष्यामः अद्यतनपाठम् आदाय भवतां कोऽपि प्रश्नः अन्या वा काचित् जिज्ञासा अस्ति कृपया उपस्थापयन्तु मान्याः। महोदय नमस्ते। नमो। महोदय ईश इति यः शब्दः अस्ति महोदय गतवर्गे भवान् पाठितं महोदय ऐश्वर्यम् इत्यर्थे स्वामी इत्यर्थे ऐश्वर्ययुक्तः। ऐश्वर्ययुक्तं महोदय स्वामी इत्यर्थे अपि प्रयुज्यते। आम् यः स्वामी भवति तस्य ऐश्वर्यं भवत्येव सर्वदा। इदानीं यथा राजा महाराजः श्रीरामः अस्ति तो महाराजः दशरथः अस्ति तस्य यत्किञ्चित् ऐश्वर्यम् अथवा पूर्णतया ऐश्वर्यं भवत्येव। इत्युक्ते महोदय फलितार्थः अस्ति न महोदय आमां तथा ऐश्वर्यस्य। वक्तुं अस्तु शक्यते। अस्तु अस्तु महोदय अपरः प्रश्नः अस्ति महोदय यः मुम् आगमः अस्ति हम्म। महोदय तस्य विधानं मृत्यु इत्यस्य यकार उत्तरोवर्ती उकारस्य अनन्तरम् अस्ति महोदय सूत्रं तु मृत्यु अन्त्यात् परः न आम् किन्तु परिभाषा पूर्वपदस्य अधिकारः अस्ति अत्र अतः समासस्य यः पूर्वपदम् अस्ति तस्य अनन्तरं महोदय तत्कारणं न न तत्र भवान् अरुर्द्विषदजन्तस्य मुम् इत्यस्य सूत्रस्य अर्थं यदा पठिष्यति अस्तु तदा अस्तु भवान् ज्ञास्यति अरुस् शब्दः द्विषत् शब्दः अजन्तः च यदि कश्चन शब्दः मृत्युशब्दः अजन्तः अस्ति तर्हि तस्य तस्य त्रिविधः शब्दाः अस्मिन् सूत्रे पठिताः अरुस् द्विषत् अजन्ताः च अजन्ताः तु बहवः भवन्ति एतेभ्यः शब्देभ्यः परतः यदा कश्चन खिदन्तशब्दः भवति जय जि धातोः खच् प्रत्ययं कृत्वा जय इति शब्दः यः अस्माभिः साधितः अत्र सः खिदन्तः वर्तते किमर्थं यतः खिदन्तः प्रत्ययस्तस्य अन्ते वर्तते सः कः खच् अतः अजन्तात् परतः खिदन्तशब्दः यदा भवति तदा तस्य अजन्तस्य मुमागमः भवति अतः स्पष्टः भवति यत् जय इति खिदन्ते परतः अजन्तशब्दः वर्तते मृत्यु तस्य मुमागमः मेदुचोन्त्यात् परः इति परिभाषया तत्र अन्त्यावयवः सन् आगत्य तिष्ठति इति भावः। अस्तु महोदय अस्तु महोदय इत्युक्ते अत्र यः खकार इत् अस्ति तस्य प्रयोजनं महोदय मुम् आगमस्य आम् कृते आम् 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 खित्यनव्ययस्य इत्यपि ह्रस्वविधानमपि प्रयोजनम् अस्ति तदर्थं खित्यनव्ययस्य इत्यपि सूत्रं रिक्ते काले पश्यतु। अस्तु अस्तु कृदन्तकक्षायां प्रचलति। आम् अस्तु कृदन्तकक्षायां तत्र विषयः चलति अद्यत्वे एषः महोदयः स्मरति। अस्तु धन्यवादः महोदय। कृदन्तकक्षा अपि निःशुल्ककक्षा अस्ति भवन्तः तत्र आगन्तुं शक्नुवन्ति यद्यपि भवत्सु बहवः अत्रापि शुल्कं यच्छन्तः सन्ति तेभ्यः धन्यवादाः तथापि भवन्तः तत्रापि पश्यन्तु यथा सौकर्यं तथा न वदामि। अन्यः प्रश्नः कोऽपि अस्ति चेत् वदन्तु मान्यः अन्यथा वयं मङ्गलाचरणम्। नमस्कारः महोदय। आम् गिरीश इत्यत्र उपन्यासे मया श्रुतं गिरिः अस्य अस्ति इति श प्रत्ययः अपि भवितुम् अर्हति। गिरीश नास्ति गिरीश शब्दे गिरिः अस्य अस्ति इति श प्रत्ययः अपि भवितुम् अर्हति इति श्रुतं। लोमादि पामादि पिच्छादिभ्यः श शनेलचः इत्यनेन तदपि भवितुम् अर्हति इति मया श्रुतम्। सत्यम्। अपि च कण्डपरशुर् इति विष्णोः नाम अपि अस्ति किल सुधन्वा कण्डपरशुर् दारुणो द्रविणप्रदः
आमां तस्यापि आ, सम्भवति भवति विष्णुसहस्रनाम स्तोत्रे अस्ति विशेषणमेव सुधर्मा खण्डपरशुः रावणोऽपि भवितुमर्हति जयकृष्णोऽपि भवितुमर्हति अतः विष्णुः अपि अस्ति शिवः अपि अस्ति परन्तु भगिनी म्यूट तत्र करोतु। तत्र परन्तु एवं भवति वाङ्मये इमाः प्रसिद्धाः संज्ञाः कस्मैचित् व्यक्तिविशेषाय प्रयुक्ताः भवन्ति। अतः शिवः अपि भवति, सः रामः अपि भवितुमर्हति, लक्ष्मणः अपि, अथवा यः कोऽपि भवितुमर्हति, परन्तु प्रसिद्धः व्यवहारः वाङ्मये पुराणेषु कृतः वर्तते सः शिवाय विष्णवे च कृतः भवितुमर्हति, अन्येषां कृते अपि कृतः स्यात् इति द्रष्टव्यम्। एषा प्रसिद्धा आख्याना अस्ति। एकं भवति प्रसिद्धं नाम, अपरं भवति तस्य नाम्नः विशेषणानि। अमरकोशे विशेषणनामानि पठितानि भवन्ति। प्रसिद्धं तु किञ्चन एकं नाम भवति, यथा कृष्णः इति प्रसिद्धा आख्या वर्तते। अन्यत् सर्वमपि विष्णुसहस्रनाम अथवा अन्यत् किमपि तत्सर्वं तानि सर्वाणि विशेषणनामानि भवन्ति। अतः भवितुमर्हति महोदय। धन्यवादः। गिरेगे ईशः अनन्तरं गिरीणाम् ईशः अपि भवितुमर्हति सः खलु? गिरीश, तत्र दीर्घः ईकारः, गिरीशः। गिरीणाम् ईशः आगन्तुं शक्यते वा? शक्यते, तथा चेत् दीर्घः ईकारः मध्ये भविष्यति, सः गिरीशः भविष्यति। गिरौ शेते यः अथवा गिरिः अस्य अस्ति इति सः गिरिशः भवति। हर शिवस्य नामसु ह्रस्व रेफोत्तरवर्ती ह्रस्व इकारः अपि श्रूयते, दीर्घः इकारः अपि श्रूयते। व्युत्पत्तिः तु उभयथा भवति। व्याकरणे तु सर्वेषामपि शब्दानां व्युत्पत्तिः सम्भवति खलु। आम्। महोदय महोदय, मया केचन प्रश्नः समूहे स्थापितः महोदय, यदि समयः अस्ति संशोधनं करोतु महोदय। एकक्षणं वदामि, समूहं पश्यामि। अमरकोशः, अच्छा हाँ, अधुनैव भवतः अद्यैव स्थापिताः सन्ति वा? जून् महोदय, समय एव न प्राप्तः महोदय। अन्तर्भावितण्यर्थः सर्वदा हेतुमत् इत्यर्थे प्रयुज्यते वा? सत्यं सत्यं। यदि स्वार्थ णिच् अन्तर्भाव्येत तर्हि तस्य प्रयोजनमेव नास्ति। यत् अन्तर्भूतः णिच् कदापि न दृश्यते, अत एव सः अन्तर्भूतः भवति। मतलब कि अंतर्भूत णिच कभी भी अस्तित्व में नहीं, स्थूल अस्तित्व में नहीं दिखाई देता, उसका अर्थ केवल वहां रहता है। तो सपोज चिंतन कीजिए, यदि स्वार्थणिच कर लिया तो वह स्वार्थणिच किया और विशेष कोई अर्थ नहीं कहेगा। स्वार्थ मतलब कि स्व स्व शब्द से वहां पर मूल धातु लिया जाएगा। तरी सह धातोः मूलः अर्थः स्वार्थः, स्वस्य अर्थः, सः तु तं णिचं विनापि आगमिष्यत्येव खलु। अतः का वा अपेक्षा। अतः अन्तर्भावितण्यर्थः सः हेतुमण्णिचैव स्वीकरणीयः। अस्तु अग्रे। तदा अकर्मकः धातुः सकर्मकत्वेन व्यवह्रियते। आम्, यदि हेतुमण्णिच अस्ति तत्तु भवत्येव, तत्तु सर हमेशा का सिद्धांत है। जो अकर्मक धातु है वह हेतुमण निच के साथ जुड़ करके सकर्मक हो जाता है। यथा भवति, अहम भवामि, अहम अत्र अ, अ, व्याकरण कक्षां भावयामि, मतलब कि मैं यहाँ पर व्याकरण कक्षा की सत्ता को करवाता हूँ, अतः तत्र सकर्मकत्वं भवति। शंभु इत्यस्य प्रसंगे अर्थं लभते सुखं भाव्यति, फलितार्थः कः? आम नाम अ, शंभु इत्यस्य प्रसंगे अर्थं लभते सुखं भाव्यति। नाम शंभु शब्द विषये पृच्छति वा भवान्? अच्छा, तत्र किं भावयति, हाँ महोदय? भावयति, हाँ हाँ हाँ, अस्तु अस्तु, भावयति। आमाम्।
नाम शं भावयति इति तत्र उक्तं खलु अन्तर्भाविने अर्थः अस्तु अस्तु हाँ मतलब कि शम अर्थात आ, मंगल उसकी महोदय सत्ता महोदय को क्षम्यतां महोदय मया एकः अर्थः लिखितः महोदय। तं पठित्वा किञ्चित् प्रतिपादनं करोतु महोदय। धन्यवादः महोदय, क्षम्यताम्। कुत्र लिखित अधः वा हा, अधमां ततः अग्रे। सः अस्माकं मनसि कश्चन विचारः संस्थाप्यते तेन संस्थाप्यते येन अस्माभिः कानिचन सुखप्रदायकं कार्यं भवति ठीक वाक्य आपका अशुद्ध है परंतु आपके भाव को मैं पकड़ लिया हूं हाँ तदेव नाम एकं भवति शं भवति तर्हि शं भवति इति यदि अर्थं स्वीकुर्मः तर्हि शम्भु इत्यनेन कस्यचन कर्तुः अर्थः न लब्धः भविष्यति केवलं भावः एव गृहीतः भविष्यति भावः नाम क्रिया केवलः सत्तारूपः व्यापारः एव गृहीतः भविष्यति हम्म। अतः प्रकृते किमुच्यते इति चेत् यः शं भावयति मतलब कि शम मंगल की सत्ता को उत्पन्न करता है हम्म, सः शंभु अस्ति अतः अत्र निजर्थः स्वीक्रियते तथा चेत् कर्तृर्थः लभ्यते अतः शंभु कर्ता भवति अस्माकं मनसि कश्चन विचारः संस्थाप्यते येन अस्माभिः कानिचन सुखप्रदायं कार्यं भवति एतद् भवान् अर्थपरतया उक्तं परन्तु एषः अर्थः व्युत्पत्त्यनुरोधेन पूर्णतया संगतः नास्ति जो आप कहना चाह रहे हैं यहाँ पर सरलार्थ बस इतना ही लेना है कि जो हमारे जीवन में शम अर्थात सुख को करता है बस पर्याप्त सम्यक् अस्तु ईशः ईष्टते इति ईशानैश्वर्ययुक्तं शीलं यस्य ईश्वरः कः विग्रहः ईष्टे इति ईश्वरः अत्र तद्धर्म तत्साधुकारी कर्ता इत्यर्थौ अपि समाहितौ तर्हि तत्र किमस्ति तत् स्थेषभासपि स कसो वरच तत्र तस्य अनुवृत्तिः अस्ति खलु इति पिछले पाठ में आं कुछ महोदय। हमने कहा था हाँ आम् प्रसंगानुरोधेन तथा भवत्येव तादृश अर्थः स्वीकरणीयः अस्तु, तो महोदय अत्र विग्रहवाक्यं किं महोदय, ईश्वर इति शब्दस्य कृते? सामान्यतया विग्रह तो एतावानपि उक्तः चेदपि चलति कः ईष्टते तावदेव बात खत्म अस्तु हाँ अस्तु वहां पर तद्धर्मार्थ तत्साधु कार्यार्थ ये सब प्रसंगानुरोध उपस्थित हो जाते हैं अस्तु महोदय। प्रायः तच्छीलार्थः अपि अस्ति तत्र इति स्मरामि पश्यतु एकवारं चानश् प्रत्ययस्य कृते एकमेव सूत्रं वा हा वचनं व्यक्तिषु चानश् इत्येव स्मरामि अहं तथापि एकवारं ट्रेस कर लेंगे चानश् हाँ मंगल द्वयमस्ति तच्छील वयोवचन व्यक्तिषु चानश् उपेय न न न, ये तो ये नहीं ये नहीं है ये तो निपातन है अनुचान शब्द का एकमेव अस्ति महोदय तत्र अस्तु अग्रिमसूत्रेषु न न न एक मिनिट् इन्धारयो शत्रुकृच्छ्रिणी अत्र तु महोदय पुनः शत्रुप्रत्ययः शत्र। शत्रुप्रत्ययः आम् आम् एवमेवम् एवम् अस्तु अस्तु शङ्कर इति शब्दस्य निर्वचनस्य कृते व्याख्याने एका पङ्क्तिः दत्ता स्पष्टीकरोतु का पङ्क्तिः सा एकक्षणं शङ्कर कुत्र अस्ति गते पाठे स्यात् खलु पशुपति शिवशूलिः शङ्करः अत्र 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 शङ्करोति कहाँ गया कहाँ गया भैया अत्र अस्ति शङ्करोति शमि धातु संज्ञामिति अच् यत्तु कां पङ्क्तिं वदति भवान् हरि ओम् कुत्र गतः हरि ओम्। हाँ, अत्र इयं पङ्क्तिः एव महोदय। शङ्करोति यत्तु क्रियों हेतु अच्छा अच्छा इति हाँ ये इति। खंडन है शायद पढ़ते हैं यत्तु क्रियों हेतु ताच्छील्यानुलोमेषु एक सूत्र है
इति टः मतलब क्षम उपपद के रहते हुए कृ धातु से टप प्रत्यय इति स्वामी इति कश्चन स्वामी वदति कोशकारः व्याख्याता स्यात् कः स्वामी इति तु द्रष्टव्यं सद्यः हम न जानामि तन्न कहते वो नहीं है क्यों अस्य एव टाप अपवादत्वा अस्य एव हाँ अस्य एव अस्य कस्य इदं यः महोदय अत्र शमिधातोः क्रियो संज्ञा समिधातोः संज्ञायाम् इत्यनेन विहितः यः अच् अस्य अचः एव ट अप टस्य अपवादत्वात् नाम ट प्रत्ययस्य अपवादः भवति एषः अच् इति अस्तु कृदन्तप्रकरणे विस्तरेण एषः विचारः चर्चितः अस्ति वंशीमहोदयादयः स्मरेयुः तत्र किमर्थं नाम टप् प्रत्ययेनापि यद्यपि सिद्ध्यति तत्र किमर्थम् अच् विहितः अत्र अच् टप् प्रत्ययस्य अपवादः भवति यदि अपवादः न स्वीक्रियेत तर्हि शङ्करी इत्यादीनि अनिष्टानि रूपाणि सिद्धानि भवेयुः अपेक्षितानि तु शङ्करा इत्यादीनि यथा टट् इत्यस्ति खलु टिड्ढाण इत्यादिना तर्हि ङीप् तत्र प्राप्तः भवति अतः शङ्करी इति न शङ्करा इत्यपेक्षितं शङ्करोति इत्यर्थे आं शङ्करस्य पत्नी तु शङ्करी भवितुमर्हति परन्तु या पत्नी नास्ति यत्र पुंयोगः नास्ति स्वाभाव्येन या शङ्करोति सा तु शङ्करा इत्येव अपेक्षितमस्ति एषः सर्वोऽपि विचारः कौमुद्यां विस्तरेण चर्च्यते अतः अत्र टप् प्रत्ययस्य अपवादः एषः अच् भवति इति भावः अवगतं वा अवगतं महोदय अत्र यः सूत्रं दत्तं शमि धातु संज्ञायां हम्म। महोदय वस्तुतः तु कृदन्त प्रकरणं धातु इत्यस्य अधिकारे एव न महोदय अत्र धातु इति पुनः पाणिनिना साक्षात् उक्ता तस्य किं तत्र सिद्धान्तः अयमेव सिद्धान्तः अस्ति प्रायः अस्तु अस्तु तदर्थं चेत् इदानीं कौमुदीं प्रविशामः वा तद् भवान् पश्यतु तत्र अस्तु धातोः इति अधिकारेण सिद्धे एव पुनः धातुग्रहणं किमपि तत्र ज्ञापयति खलु अस्ति खलु सिद्धान्तः भवता एतावत् पठितं चेत् तर्हि सः सिद्धान्तः अपि पठितः स्यादेव खलु किमस्ति महोदय मङ्गलं वदतु अन्यत् कार्यमस्ति अस्तु अस्तु एकक्षणम् संज्ञायाम् अस्ति न महोदय इत्युक्ते संज्ञा यदि अस्ति तर्हि महोदय ट प्रत्ययस्य बाध्य पुनर्धातुग्रहणं बाधकविषयविवृत्यर्थम् एतत् पङ्क्तिं आ, भवान् रिक्तकाले पश्यति आ, सम्यक् हा किं वदति भवान् संज्ञा अस्ति महोदय अहम् एवं मन्ये महोदय यः ट प्रत्ययस्य विहितः न महोदय क्री इति हा सूत्रेण हा सः धातो इति अस्य सूत्रस्य निर्देश आधारेण यत्र संज्ञा प्राप्नोति यथा शङ्करः तत्र महोदय ट प्रत्ययस्य बाधनम् अस्ति महोदय तेन कारणेन यदि इत्युक्ते यदि धातो अस्ति धातो सह यदि अ, अत्र यथा शङ्करा इति संज्ञा न न न न, प्राप्तः तत्र पश्यतु क्रियों हेत्वादिषु टो मा भूत क्री धातु से हेत्वादि अर्थों में ट हाँ, प्रत्यय न हो इस बात को हाँ। ज्ञापन करने के लिए पुनः धातु का ग्रहण है अस्तु अस्तु महोदय अस्तु इति तावदेव अस्तु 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 महोदय धन्यवादः महोदय तदर्थं भवान् यदि एतादृशीः जिज्ञासाः इतोपि सूक्ष्मतया ज्ञातुम् इच्छति कृदन्तकक्षामपि शृणोतु फ्री अस्ति अतः तस्य लिङ्क् नास्ति चेत् प्रेषयामि अत्यन्तं सूक्ष्मतया अत्यन्तं विस्तरेण तत्र बोध्यते हा तथापि अस्तु मध्ये मध्ये चिन्ता नास्ति चर्चा भवितुमर्हति अस्तु धन्यवादः महोदय हा। बहुत धन्यवादः अन्यः प्रश्नः कस्यचित् महोदय एक अन्य अस्ति महोदय शिव इत्यस्य निष्पत्ति तदा महोदय भवान् उक्तवान् महोदय शिवम् अस्य तत् अस्ति इति अथवा शिवम् आ, अस्मिन् आ, अस्ति इति तत्र न महोदय तत्र शी योग वन प्रत्यय महोदय तत्र या शीङ् इति धातु या दीर्घ इकार अस्ति महोदय सः ह्रस्व इकारे परिणम्यते आम् निपात्यते महोदय हा केनचित् सूत्रेण अस्ति महोदय या साक्षात् दत्तं महोदय तत्र निपातनं भवितुम् अर्हति अथवा बहुलग्रहणसामर्थ्यात् तु किमपि भवितुम् अर्हति एकवारं तत्र अस्माभिः किमस्ति तत् सर्वनिघ्रीश्वरीश्वलश्व शिव सम्यक् सम्यक् निपातनमेव निपातनवशादेव ह्रस्वः अस्तु अस्तु शूद्र साक्षात् एव निपातितः खलु एषः शब्दः अतः अस्तु अस्तु महोदय एक अन्तिम सन्देहः अस्ति महोदय क्षम्यतां महोदय कमल इति कमलम् इति यः निष्पत्तिः अस्ति न महोदय वयं यद्यपि बहुवारं चर्चां कृतवन्तः तत्रापि महोदय यथा भवान्
गतवर्गे अपि उक्तवान् महोदय, कमल इत्युक्ते वृषोदर आदि गणे पाठिता कम धातु, हम्म। तस्य तस्य क्लच इत्युक्ते अल् प्रत्ययं कम धातुः योजयित्वा। नास्ति कोऽपि, कम धातुः नास्ति। क शब्दः जलार्थे अस्ति। कम अर्थात जलम, अलति अर्थात अलंकरोति इत्यर्थे क इति उपपदे अल धातोः अच् प्रत्ययः यदि क्रियते तदा अपि तत्र कमल इति शब्दः सिद्धः भवति। क इति अथवा धातु। कमुकान्तौ इति धातुः अस्ति, आम् तस्मात् महोदय। धातोः वृषादिभ्यश्च इति उणादौ तत्र शब्दाः कलच् प्रत्ययान्ताः पठ्यन्ते। तेन कलच् प्रत्ययः कृतः कम धातोः यदि, तदापि कलच् प्रत्ययः सिद्धः भवति। कम आ- कम कम नाम कमुकान्तौ इति धातुः, पुनः आ- कम इति शब्दः जलार्थे, एवम् उभयथा अत्र व्युत्पत्तिः सम्भवति। अस्तु अस्तु, किन्तु महोदय यः कम कान्तो इति धातुः अस्ति हम्म। महोदय, यदि वृषोदर इति गणे वयं सूत्रं पश्यामः तत्र, वृषादिगण। वृषादिगणे महोदय, तत्र बुक् आगमा दत्ता महोदय। बुक् कः? आगमे कृते तत्र महोदय कम्बल इति पदं सिद्धम्। कम्बल इति वा? आम् महोदय, तत्र कमल इति पदं न सिद्ध्यति। अतः महोदय नैव, मया अत्र भवान् प्रश्नः। एकं कार्यं करोतु, पश्यतु, क्षणमेकम्, उणादिं गच्छतु। जस्ट टाइप हियर वंस कलच। कलच नहीं तो कल ही आ जाए। हाँ, कल आ हाँ, जाएगा महोदय। अत्र अस्ति। हाँ, वृषादिभ्यश्चित् अस्ति खलु, कि आम् महोदय। वृषादियों से जो है कल प्रत्यय पढ़ा जाए वो चित्त होता है। चित्त का अधिदेश इसमें किया जाता है किसी स्वर विशेष को लेकर के। तो अब हाँ, भवान अत्र एतद् दृष्टवान्। अत्र गणसूत्रमस्ति महोदय, कमेर् बुक् च। कमेर् बुक् च, हाँ, त्यजतु तर्हि, किमपि नास्ति अत्र। वृषादिगणः आकृतिगणः स्वीक्रियते। अत्र अच्छा। कलच् प्रत्ययस्य साधनाय कम धातोः अपि तत्र अंतर्भावः भवति। वृषादिगणः में यही पर्टिकुलर शब्द है ऐसा नहीं है। प्रयोगवशात अत्र पश्यत, बाहुलकाद बाहुल, उणादयो बहुलम ऐसा कहा है ना सूत्रकार ने, सीधा ही। तो बहुल ग्रहण से तो आप कुछ भी कर लीजिए, क्वचित प्रवृत्ति क्वचित अप्रवृत्ति क्वचित विभाषा क्वचित अन्य देव। अतः घबराने की जरूरत नहीं है। साक्षात यदि नापि लभ्यते तथापि तत्र सिद्धि भवितुमर्हति। इसमें कोश शास्त्र प्रमाण होता। सभी शब्द उणादियों से भी नहीं सिद्ध होते भैया। अनंत हैं शब्द। तो भाष्यकार ने वहां पर अनुमति दे रखी है, कोई नहीं, तुम उन शब्दों, जो शब्द अष्टाध्यायी से उणादि से किसी से भी सिद्ध नहीं हो रहे, वहां पर धातु प्रकृति और प्रत्यय की स्वयं कल्पना कर लो और शब्द की सिद्धि कर लो, बात खत्म। एवं अपि अस्तु। इत्युक्ते महोदय, वृषादि इति आकृतिगणं मत्वा हाँ। कमल इति अपि सिद्ध्यति। हाँ। अस्तु हाँ। अस्तु, धन्यवादः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः स्येव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र त्रिंशस्य पाठस्य प्रथमकाण्डस्य स्वर्गवर्गस्य त्रिंशः एषः पाठः सम्पन्नः। अग्रिमे पाठे अन्यानि शम्भोः नामान्तराणि आदाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्य नमो नमः। धन्यवादः।